वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः सर्वाभ्यः स्वागतं सुस्वागतं च व्याहरामि। अहं प्रोफेसर किशोरचंद्र पाढ़ी। इदं प्रथमं पत्रं भवति। ग्रन्थस्य नाम लघुशब्देन्दुशेखरः। लघुशब्देन्दुशेखरग्रन्थस्य संज्ञाप्रकरणस्य सूत्रं भवति हलन्त्यम्। हलन्त्यम् इति सूत्रं समाश्रित्य व्याख्यानं करिष्यते। अस्य पाठस्य मुख्यांशाः भवन्ति। सूत्रार्थः हलन्त्यम् आदिरन्त्येन सहेता इति अनयोः अनन्याश्रयदोषः। दीक्षितमते अनन्याश्रयदोषपरिहारोपायः। नागेशमते अनन्याश्रयदोषपरिहारोपायः। भाष्यकारस्य मते अनन्याश्रयदोषपरिहारोपायः। अधुना हलन्त्यम् इति सूत्रस्य व्याख्यानात् प्राक् उपक्रमः प्रस्तूयते। हलन्त्यम् इति सूत्रं पाणिनीय अष्टाध्यायी ग्रन्थे एकवारं पठितम्। प्रथमाध्यायस्य तृतीयपादस्य तृतीयं सूत्रम् इदं। परन्तु सिद्धान्तकौमुद्यां भट्टोजिदीक्षितेन वारद्वयं सूत्रमिदं पठितम्। अनन्याश्रयदोषवारणाय हलन्त्यं सूत्रम् आवर्त्य व्याख्यायते। पाणिनिः अर्थद्वयबोधकम् एकमेव सूत्रं तन्त्रेण पाठितवान्। तुल्यरूपत्वे सति अनेकार्थबोधकत्वं तन्त्रत्वं। तदुक्तं वाक्यपदीये आवृत्ति शक्तिहीनार्थे वाक्ये सकृदपि श्रुते लिंगादवा तंत्रधर्मात्वा विभागो व्यवतिष्ठते। एवं प्रकारेण तंत्रस्य अर्थः वाक्यपदीये प्रदर्शितः। उदाहरणं यथा अख्याः भज्यन्तां भुज्यन्तां दिव्यन्ताम् इत्यत्र अख्यपदेन सकृतुच्चरितेन शकटांग कमलाख्य देवनशलाकानां बोधः तंत्रबलेन भवति। तथैव अत्रापि सकृत उच्चरितेन हलन्त्यम् इत्यनेन अर्थद्वयो विषयको बोधः तंत्रेण जायते। आवृत्त्या च बोधॄणाम् अर्थद्वयस्य बोधः बोभूयते। प्रथमस्य हलन्त्यं सूत्रस्य अर्थो भवति हल सूत्रस्य अन्त्यम् इति स्यात्। अनेन हल सूत्रस्थस्य लकारस्य इत्संज्ञा भवति। ततः आदिरन्त्येन सहेता इति सूत्रेण हल संज्ञा अर्थात प्रत्याहारः सिद्ध्यति। उपदेशे अन्त्यं हल इत्स्यात् इति द्वितीय सूत्रस्य अर्थो भवति। अनेन सूत्रेण जस् तस् इत्यादिषु सकारस्य संज्ञा प्राप्नोति। अत्र संज्ञा वारणाय न विभक्तौ तस्माः इति सूत्रं सार्थकं भवति। न विभक्तौ तस्माः इति सूत्रं भवति संज्ञा निषेध सूत्रम्। यदि अत्र तंत्रः आवृत्तिः वा न स्वीकरिष्यते तर्हि हलन्त्यम् इत्यत्र हल पदेन
हल विलखने इति धातुः चतुर्दशम हल इति सूत्रं वा ग्रहीतुं शक्यते। तथा सति न विभक्तौ तु स्माः इति सूत्रं व्यर्थं स्यात्। यतो हि विभक्तिस्थस्य तवर्गस्य सकारस्य मकारस्य च केनापि सूत्रेण इत्संज्ञा न प्राप्ता। यदि हल्पदेन चतुर्दश सूत्रं गृह्यते तर्हि लकारस्य एव इत्संज्ञा प्राप्नोति। यदि हल विलिखने धातुः स्वीकरिष्यते तर्हि हल धातुः लकारस्य एव इत्संज्ञा भवति। तवर्गस्य तथ दध न सकार मकार इति येषां वर्णानाम् इत्संज्ञा एव न प्राप्नोति। यदि इत्संज्ञा न प्राप्नोति तदर्थं न विभक्तौ तुस्माः इति सूत्रं किमर्थं? निषेधस्य का आवश्यकता? शिरो नास्ति व्यथा कुतो इति न्याय। यतो हि विभक्तिस्तस्य तवर्गस्य सकारस्य मकारस्य च केनापि सूत्रेण इत्संज्ञा न प्राप्त। अतः इत्संज्ञा निषेध विधानं व्यर्थं स्यात्। प्राप्तौ सत्यां निषेधः सार्थकः तस्मात् न विभक्तौ इत्यस्य सार्थक्याय हलन्त्यं सूत्रे हल्पदेन व्यञ्जनग्रहणं स्वीकर्तव्यम्। तेव हल इति एकः प्रत्याहारः इति अङ्गीकरणीयः। अधुना हलन्त्यं सूत्रस्य अर्थः उपस्थाप्यते। प्रथमन्तम् एकं पदं सूत्रं हलि अन्त्यं हलन्त्यम् इति सप्तमी तत्पुरुष समासः सप्तमी संडेहि इति सूत्रे सप्तमी इति योग विभागं स्वीकृत्य सप्तम्यन्तेन पदेन साकं सुबन्तं समस्यते इति अर्थः करणीयः। एवं च सप्तमी संडेहि इति सूत्रेण सप्तमी तत्पुरुष समासः विधीयते। अथवा सहसुपा सूत्रेण सुप्सुपा समासः स्वीकरणीयः। उपदेशे अजनुनासिक इति सूत्रात् उपदेशे इति पदम् इत् पदं च अनुवर्तेते। अत्र सूत्रे हलन्त्यम् इति पदम् उद्देश्यम् इत् पदं विधेयम्। हलन्त्यम् इति संज्ञासूत्रम् हलन्त्यम् इति संज्ञि इति संज्ञा। अत्र हलन्त्यम् आदिरन्त्येन सहेता इति अनयोः अनन्याश्रय दोषः सर्वैः व्याख्याकारैः प्रदर्शितः। अस्य दोषस्य विषये अधुना चर्चा क्रियते। का नाम कः अनन्याश्रय दोषः? परस्पर अपेक्षत्वम् अनन्याश्रयत्वम् स्वज्ञप्त्यधीन ज्ञप्तिकत्वम् अनन्याश्रयत्वम्। हलन्त्यम् इत्यत्र हल पदार्थ ज्ञानम् आदिरन्त्येन सहेता इति सूत्राधीनम्। हकारादि लान्त समुदाय घटक वर्णानां हल पदेन बोधः प्रत्याहार सिद्धिं विना न संभवति। प्रत्याहार निर्माणाय आदिरन्त्येन सहेता इत्यस्य वाक्यार्थबोधः अपेक्षते। वाक्यार्थबोधे पदार्थ उपस्थितिः कारणम् इति न्यायः वर्तते। आदिरन्त्येन सहेता सूत्रस्यार्थबोधः इत्पदशक्ति ज्ञानं विना न संभवति। इत्पदशक्ति ज्ञानं च हलन्त्यम् इति सूत्राधीनम्। अतः पदार्थस्य ज्ञानम् इत्पदार्थ ज्ञानाधीनम्। हल पदार्थस्य ज्ञानम् हल पदार्थ ज्ञानाधीनम्। अतः हल पदार्थस्य ज्ञानम्
कथम संभवति यदि आदिरन्तेन सहेता इति सूत्रम न स्यात्। अतः परस्परम ज्ञानम परस्पर ज्ञानाधीनम, अतः अनन्याश्रय दोषः आपतति। अनन्याश्रयाणि कार्याणि न भवन्ति, अनन्याश्रयाणि कार्याणि न प्रकल्प्यन्ते इति भाष्यकारेण निगदितम्। यत्र अनन्याश्रय दोषः भवति तत्र कार्यं न सिद्ध्यति। अतएव अनन्याश्रय दोष परिहाराय ग्रंथकाराः व्याख्याकाराः जतन्ते। आदौ दीक्षितमते अनन्याश्रय दोष परिहार उपायः विविच्यते। अनन्याश्रय दोष वारणाय दीक्षितेन हलन्त्यम सूत्रस्य आवृत्ति कृता। अर्थात हलन्त्यम हलन्त्यम इति सूत्रद्वयं तेन पठितम्। हलिति यत् चतुर्दश सूत्रम् अन्तिमं सूत्रं वर्तते तत्र अन्त्यम् इत्स्यात् इति प्रथम सूत्रस्य अर्थ। अर्थात हल सूत्रस्य लकारस्य इत्संज्ञा अनेन प्रथमेन हलन्त्यं सूत्रेण विधीयते। अनेन सूत्रेण पदार्थ ज्ञानम इत पदार्थ ज्ञानम संजातम। ततः आदिरन्तेन सहेता इति सूत्रस्य अर्थबोधः संपद्यते। एवं च हल प्रत्याहारस्य निष्पत्तिः जाता। ततः हलन्त्यम इति द्वितीय सूत्रस्य अर्थबोध जायते। द्वितीय सूत्रस्य अर्थबोध कथं भवेत्? द्वितीय सूत्रस्य कः अर्थः? उपदेशे अजनुनासिक इति सूत्रात् उपदेशे इति पदम् इत इति पदम् अनुवर्तते। पदद्वयम् अत्र अनुवर्तते। तथा च द्वितीय सूत्रस्य अर्थो भवति उपदेशे अन्त्यं हल इति स्यात्। अर्थात उपदेशावस्थायां विद्यमानम् अन्त्यं हल नाम व्यञ्जनवर्णः इत्संज्ञकं स्यात् इति सूत्रार्थ निष्पन्नः। इत्थम् अनन्याश्रय दोषस्य परिहारो भवति इति नागेशस्य अभिमतम्। इति न इति दीक्षितस्य अभिमतम्। यद्यपि नागेशः लघुशब्देन्दुशेखरे अयं नागेशः लघुशब्देन्दुशेखरे आलोचयति, किन्तु एतत् दीक्षितस्य मतम्। नागेशमते अनन्याश्रय दोष परिहारः उपायः विवेच्यते। अनन्याश्रय दोष परिहाराय नागेशेन उपायत्रयं प्रदर्शितम्। एवं च तस्य प्रत्याख्यानम् अपि कृतम्। अन्ते भाष्यमतं समर्थितम्। नागेशः आदौ अनन्याश्रय दोष परिहाराय प्रथमम् उपायं प्रस्तौति। हजवरट् इति सूत्रात् आरभ्य हल इति सूत्रं यावत् 10 सूत्राणि आवर्त्य शशर इति अन्तं समुदायम् उद्दिश्य, अर्थात 9 सूत्राणि उद्दिश्य दशमेन आवर्तितेन हल इति सूत्रेण हल संज्ञा विधेया। अर्थात हयवरट् लण इति 9 सूत्राणि उद्दिश्य हल इति दशमं सूत्रं कृतम्।
एवं च हल सूत्रेण हल संज्ञा विधेया इति नागेशस्य अभिप्राय। एकैकस्य आवर्तमानस्य क्रमवतां वर्णानां ज्ञाने उपयोगो भवति। अन्यस्य च आवर्तमानस्य संज्ञा संज्ञे भावे उपयोगः स्यात् इति भावः। अर्थात हयवरट सूत्रतः आरभ्य सससर पर्यन्तं पठितानां वर्णानां हल संज्ञा भवति। अतः आदिरन्तेन सहेता इति सूत्रं विना संज्ञिनः हल पदार्थस्य ज्ञानं सुलभम्। एवं च अनन्याश्रय दोषः न प्रसज्यते इति नागेशः कथयति। किन्तु अन्ते प्रथम उपायस्य प्रत्याख्यानं स्वयं नागेशः विदधाति। दशसूत्राणाम् आवृतौ महद्गौरवं प्रसज्येत हलन्त्यम् इति एकस्य सूत्रस्य आवृतौ हलन्त्यं हलन्त्यम् इति उक्ते लाघवं भवति। गौरवत्वात् समाधानमिदं न समीचीनम्। नागेशः अधुना द्वितीयम् उपायं प्रस्तौति। अनन्याश्रय निराकरणाय द्वितीयः उपायः नागेशेन उपस्थापितः उपदेशे अजनुनासिक इत् एकम् इत्संज्ञा विधायकं सूत्रम् अष्टाध्यायी ग्रंथे वर्तते। अनेन सूत्रेण अज्वर्णानाम् इत्संज्ञा विधीयते। अयम् अज्वर्णः अन्त्ये तिष्ठतु आदौ वा भवतु, यदि अनुनासिकः स्यात् तर्हि तस्य इत्संज्ञा भवति। हलन्त्यम् इति द्वितीयम् इत्संज्ञा विधायकं सूत्रम् अस्ति। अनेन सूत्रेण अन्त्य हल वर्णानाम् इत्संज्ञा विधीयते। अधुना नागेशः कथयति उपदेशे अजनुनासिक इत् हलन्त्यम् इति सूत्रद्वयस्य स्थाने सूत्रत्रयम् अस्तु। एवं च यत् विवदमानं पदं वर्तते हलपदं, यत्पदम् आश्रित्य अनन्याश्रय दोषः निपतति तत् हलपदम् अत्र न ग्रहणीयम्। हलपदं विहाय सूत्रद्वयस्य स्थाने सूत्रत्रयं करणीयम् इति नागेशः कथयति। तद् यथा उपदेशे इदन्त्यम् इति प्रथमं सूत्रम्, अचीति द्वितीयं सूत्रम्, अनुनासिकः इति तृतीयं सूत्रम्। एवं च अत्र हल ग्रहणं न कर्तव्यम्। उपदेशावस्थायाम् अन्त्यम् इत्संज्ञकं भवति इति प्रथम सूत्रस्य अर्थः। अर्थात उपदेशे इदन्त्यम् इति सूत्रस्य अर्थः भवति उपदेशावस्थायाम् अन्त्यम् इत्संज्ञकम्। अनेन सूत्रेण अन्त्यानां हल्वर्णानाम् अच्वर्णानां च उभयशां वर्णानाम् इत्संज्ञा भवति। अन्त्यम् अल् हल्वा भवतु अज्वा भवतु न कश्चित् दोषः। यदि उपदेशावस्थायाम् अन्त्ये हल्वर्णः अस्ति अथवा अच्वर्णः अस्ति, तस्य वर्णस्य इत्संज्ञा उपदेशे इदन्त्यम् इति सूत्रेण भवति। एवं
द्वितीयं सूत्रं भवति अच् इति। पूर्वेण सूत्रेण अन्त्यस्य अचः इत्संज्ञा विधीयते। इदं सूत्रं तु अनन्त्यार्थम्, अर्थात यह अच् अन्ते नास्ति तस्य इत्संज्ञा विधानाय इदं द्वितीयं सूत्रम्। यथा अनङ् ततङ् इत्यादौ नकार घटक अकारस्य तकार घटकस्य अकारस्य च अच् इति द्वितीयेन सूत्रेण इत्संज्ञा विधीयते। एतदर्थं द्वितीयं सूत्रं कृतं। तृतीयं सूत्रं भवति अनुनासिक इति। सर्वविधस्य अचः इत्संज्ञा पूर्वेण सूत्रद्वयेन सिद्ध्यते। प्रथमेन सूत्रेण अन्त्य वर्णानाम् अजवर्णानां हल्वर्णानां इत्संज्ञा भवति। एवं च द्वितीय सूत्रेण अनन्तस्य अचः इत्संज्ञा भवति। तर्हि इदम् अनुनासिकः इति तृतीयं सूत्रं किमर्थम् इति जिज्ञासायां नियमार्थम् एतद् भवति इति नागेशः कथयति। पूर्वसूत्रात् अचः इत्यनुवर्तते। अचः अनुवृत्त्या अचेति इति भवति, तर्हि अनुनासिक एव इति नियमयति। अनेन निरनुनासिकस्य अचः इत्संज्ञा व्यावृता भवति। किं फलं? रु शब्दे इति धातोः ऊकारस्य इत्संज्ञा न भवति, यतोहि रु धातु घटकः न अनुनासिकः। अत्र प्रश्नः आगच्छति, अनन्तरस्य विधिर्भवति प्रतिषेधो वा इति न्यायो वर्तते। अनेन अनन्तर उक्तस्य अचिति सूत्रस्य एव बाधो भवति। अर्थात् अचित्यनेन अनुनासिकस्य अचः इत्संज्ञा इति नियम्यते। परन्तु उपदेशे इदन्त्यम् इति यत् प्रथमं सूत्रं वर्तते तेन निरनुनासिकस्य अचः इत्संज्ञा न वारिता इति शंका जागर्ति। वस्तुतः एतादृशी शंका न करणीया। अत्र न कश्चन दोषः। अजनुनासिकः इति एकमेव सूत्रं करणीयम् आसीत्। अच् अनुनासिकः इति सूत्रद्वयस्य स्थाने अजनुनासिकः इति एकमेव सूत्रं करणीयं, परन्तु अचिति पृथक् सूत्रं कृतम्, अनुनासिकः इति पृथक् सूत्रं करणं, सूत्रद्वयं कृतम्। अतः योग विभाग सामर्थ्यात् अनन्तरस्य विधिर्भवति प्रतिषेधो वा इति न्यायं बाधित्वा व्यवहितस्यापि तेन नियमः। तथा च उपदेशे इदन्त्यम् अच् इति उभयोः सूत्रयोः अनुनासिक इति सूत्रेण नियमः क्रियते। तर्हि पुनरपि प्रश्नः आगच्छति, अनुनासिकः चेत् इति स्यात् तदा अजेव इति विपरीत नियमः कथं न स्यात् इति प्रश्नः समुदेति। यदि अनुनासिकः इति तृतीयं सूत्रं नियमार्थं भवति, नियमं करोति, तर्हि अनुनासिकः चेत् इति स्यात् तथा अजेव इति विपरीत नियमः अपि भवतु इति शंका। वस्तुतः मिदोचन्त्यात् परः इति ज्ञापकात् विपरीत नियमो न स्यात्। मिदोचन्त्यात् परः इति सूत्रस्य मकारस्य इत्संज्ञकस्य कुत्रापि नियमेन वारितत्वात् असत्त्वेन उदाहरणं नोपलभ्यते। अतः
मिदोचन्त्यात् परः इति सूत्रम व्यर्थम स्यात् यतो हि मकारः अनुनासिकः मकारस्य अच्त्वाभावात् तस्य इत्संज्ञा न भविष्यति। मकार इत्संज्ञकः असंभवः अतः मिदोचन्त्यात् परः इति सूत्रस्य उदाहरण अभावात् सूत्रम व्यर्थम स्यात्। अतः विपरीत नियमस्य कल्पना असंगता स्यात्। इत्थम् उपदेशे इदन्त्यम् अच् अनुनासिकः इति सूत्रत्रयकरणेन हल ग्रहणं नावश्यकम् अनन्याश्रयश्च न भवति हल ग्रहणाभावात् लाघवम् अपि भवति। अतः सूत्रावृत्तिः नावश्यकी इति नागेशेन प्रतिपादितम्। अत्र सूत्रत्रयकरणे पारायणादौ अदृष्टहानिः स्यात् इति शंका। अत्र सूत्रद्वयस्य स्थाने सूत्रत्रयं विधाय हल ग्रहणं च प्रत्याख्याय अनन्याश्रय दोष परिहारः नागेशेन कृतः किंतु अयम् उपायः न युक्तः इति शंका आगच्छति। किमर्थम् इति चेत् न सूत्रत्रयस्य करणेन सूत्रभेदः भवति। सूत्रभेदेन पारायणादौ अदृष्टहानिः स्यात्। पाणिनीय व्याकरणस्य वेदांगत्वात् वेदांग पारायणजन्यं पुण्यफलम् अस्य पारायणे प्राप्यते। यदि सूत्रन्यासः क्रियेत सूत्रद्वयस्य स्थाने सूत्रत्रयं स्यात् तर्हि अपाणिनीयं भवति इति भाष्ये उक्तम्। अतः अदृष्ट प्रयोजनं नोपलभ्यते इति शंका जागर्ति। अस्याः शंकायाः समाधानम् उपस्थाप्यते। वस्तुतः अस्य न्यासस्य लघुत्वेन अपाणिनीयत्वं न स्यात्। नागेशेन प्रदर्शितः सूत्रत्रयस्य न्यासः पूर्वसूत्रद्वयापेक्षया लघुभूतः यतो हि हलपदं निष्कासितम् अतः अपाणिनीय दोषः न पतति। किं प्रमाणम्? यदि लघुभूतः न्यासः भवेत् तर्हि अपाणिनीय दोषः नापतति इति अर्थे किं प्रमाणम्? भाष्यवचनमेव प्रमाणम्। तमेव सूत्रभेदं कथयन्ति यत्र तदर्थकमेव अन्यभूतं सूत्रं क्रियते अथवा तद अपेक्षया अधिकं क्रियते। यदि तदेव सूत्रं संक्षिप्य प्रदर्श्यते तर्हि सूत्रस्य भिन्नरूपता नास्ति। असौ सूत्रभेदः न दोषाय कल्प्यते। तदुक्तं पतंजलिना अचः उपसर्गात्तः इति सूत्रे भाष्ये सूत्रभेदं तम् उपाचरन्ति यत्र तदेव अन्यत् सूत्रं क्रियते भूयो वा यदि तदेव उपसंहृत्य क्रियते नासौ सूत्रभेदः इति। अर्थात अत्र अपाणिनीय दोष नास्ति। यथा संभवं दृष्टं प्रयोजनं परिकल्प्य अदृष्टार्थकत्वं मंतव्यं। सति संभवे दृष्ट प्रयोजन द्वारेण अंगानाम अदृष्टार्थकत्वं स्वीक्रियते। असति संभवे शुद्धम अदृष्टार्थकम् इति भाष्यस्य आशयः। अत्र
यह इति यह उपायः नागेशेन प्रदर्शितः तस्य उपायस्य प्रत्याख्यानम् भवति। तेनैव नागेशेन प्रत्याख्यानं कृतं तस्मिन् विषये विचारः उपस्थाप्यते। यद्यपि सूत्रत्रयकरणेन अनन्याश्रयदोषस्य परिहारो भवति लाघवं च भवति तथापि ज्ञानजनकमनोव्यापारगौरवत्वात् न ग्रहणीयोऽयं पक्षः। हलन्त्यम् इति सूत्रस्य आवृत्तिकल्पनापेक्षया योगविभाग नियम ज्ञापकाश्रयणे गौरवं भवतीति नागेशस्य अभिप्रायः। वर्णानाम् अभिव्यक्तये यनकः यः कंठादि अभिघातः तस्यैव गौरवत्वेन गृह्यते। अर्थात उच्चारणजन्यं गौरवमेव स्वीकर्तव्यं, मानसिक व्यापार गौरवं गौरवत्वेन न ग्रहणीयम् इति एतादृशी राजाज्ञा न वर्तते। अर्थात ज्ञानजनक मनोव्यापार गौरवम् अपि गौरवत्वेन स्वीकरणीयम् इति तस्य अभिप्रायः। सूत्रावृत्त्यपेक्षया सूत्रत्रयनिर्माणं नियमाश्रयणं योगविभागसामर्थ्यात् न्यायस्य वाधनं विपरीतनियमवारणाय ज्ञापकस्य समाश्रयणम् इति एतेषां मानसिकवृत्तिव्यापाराणां समाश्रयणे अतिगौरवं स्यात्। तदपेक्षया हलन्त्यम् इति सूत्रं हलन्त्यम् इति वारद्वयम् आवर्त्य अनन्याश्रयदोषपरिहारे लाघवं भवति। अनन्याश्रयदोषपरिहाराय तृतीयो उपायः नागेशेन प्रदर्शितः। द्वितीयो उपायः अधुना विविच्यते। केषांचित् प्राचीनानां मतमिदम् आदिरन्तेन सहेता इति सूत्रे सह युक्त इता एतादृशः संधिविच्छेदः कृतः। अत्र इति पदं न इत्संज्ञकम्, इता इति न तृतीयान्तपदम्। अतः ईत् पदार्थ ज्ञानाय हलन्त्यम् इति सूत्रं नापेक्षते। किंतु इता इति प्रथमान्तपदम् ई धातोः तृच् प्रत्यये इतृ इति रूपं निष्पन्नम्। इतृ शब्दस्य प्रथमा विभक्तौ एकवचने इता इति पदं सिद्धम्। इता इति प्रथमान्तं पदम्। धातोः तृच् प्रत्यये आङ् उपसर्गेण संबन्धे उमङ्गश्च इति पररूपे सह इत्यनेन साकं समास प्रथमैकवचने सहेता इति रूपं सिद्धम्। सह नाम समम्, आ समन्तात्, इति बुद्धि विषयं गच्छति इति सहेता अर्थात मध्यमो वर्णः। अर्थात सहेता शब्दस्य अर्थो भवति मध्यमो वर्णः। अतः अनन्याश्रय दोषो न प्रसज्यते। अधुना तृतीय उपायस्य प्रत्याख्यानम् अपि नागेशेन क्रियते। अधुना प्रत्याख्यान उपायः विवेच्यते। इता इत्यत्र इत्संज्ञार्थस्य अविवख्याकृता इति वक्तुं न शक्यते। अनन्याश्रय दोषस्य परिहाराय यः उपायः भाष्यकारेण प्रदर्शितः सः प्रयासो
व्यर्थः स्यात्। तस्मात् प्रतीयते यत् कट्टि वि इत्यत्र प्रश्लिष्टात् ई धातोः इंगतौ इति धातोः सह आंग पूर्वकात् तृच प्रत्ययो न भवति। भाष्ये कटि इति धातोः बि इत्यत्र ई धातोः प्रश्लेषः भाष्यकारैः अंगीकृतः। तत्र जहाँ प्रश्लिष्टः ई धातुः तस्मात् एवं च इंगतौ धातोः सह आंग पूर्वकात् तुच् प्रत्ययो न भवति। इणगतौ इति धातुः वर्तते। तस्मात् धातोः यदि तृच् प्रत्यय भवेत् तर्हि इंगि पररूपम् इति सूत्रं बाधित्वा एत्ये धतु ठस्यु इति सूत्रेण वृद्धि प्राप्नोति। वृद्धौ सत्यां सहेता इति रूपं स्यात् न तु सहेता। इक् स्मरणे इंग अध्ययने इति धातोरपि तृच् प्रत्ययो नैव भवति। यतोहि तत्र आंग उपसर्गः आदौ व्यवह्रियते। अतः उक्त व्युत्पत्त्या मध्यमो वर्णः इत्यर्थः न प्रतीयते। आंगः समन्तात् इत्यर्थस्य अन्वयोऽपि न संघटते। तथा च आंग उपसर्गः व्यर्थः स्यात्। एवं च सहेता पदं मध्यगवर्णे अर्थे रूढ़िः इत्यपि वक्तुं न शक्यते। यतः रूढ़ि इत्यत्र कोशादिकं किंचित् प्रमाणं नोपलभ्यते। कोशे कुत्रचित् सहेता शब्दः रूढ़ि अर्थे न व्यवहृतः। अतः गत्यंतर अभावात् सूत्रावृत्त्या अनन्याश्रय दोषं परिहरति दीक्षितः इति नागेशः समाधत्ते। नागेशः उपाय त्रयं प्रदर्शितवान् एवं च तस्य प्रत्याख्यानमपि तेनैव कृतम्। अधुना अनन्याश्रय दोष निराकरणे भाष्यमतम् आलोच्यते। भाष्ये अनन्याश्रयम् आशंक्य हलन्त्यम् इत्संज्ञं भवति लकारश्च इति भवति इति वक्तव्यम् इति उक्त्वा अन्ते एकशेष निर्देशात् वा सिद्धम् इति उक्तं पतंजलिना। हल च हल हलन्त्यम् इति उक्तम्। अनन्याश्रय दोषवारणाय संपूर्णस्य सूत्रस्य आवृत्तिः भाष्यकारस्य न इष्टा। भाष्ये अनन्याश्रय दोषं वीक्ष्य हल अन्त्यं चरमम् इत्संज्ञं भवति लकारश्च संज्ञो भवति इति वक्तव्यम् इति समाहितम्। ततः एकशेष निर्देशात् वा सिद्धम् इति प्रतिपादितम्। एकशेषस्य स्वरूपं भवति हल च हल हलन्त्यम् इति उक्तम्। कृतः एकशेषो यस्मिन् स कृतैकशेषः तथा भूतेन हल पदेन अन्त्य शब्दस्य संबंध्य सामान्य षष्ट्या षष्ठी तत्पुरुष समासो विधेय। अत्र अवयव अवयवी भावे षष्ठी न स्यात्। यतोहि हल सूत्रस्य अन्त्यम् इति अर्थे अवयव अवयवी भावो मुख्यो भवति। परंतु हल प्रत्याहार बोध्यस्य हल रूपस्य अन्त्यस्य च ऐक्यात् परस्परं भेदो नास्ति। अतः संबंध सामान्य
निरूप्य निरूपक भावे षष्ठी इति नागेशेन प्रोक्तम्। तेन षष्ट्यन्तस्य हल पदस्य अन्त्येन सह समासो विहितः। अर्थात हलः अन्त्यम हलन्त्यम इति। द्वन्द्वान्ते द्वन्द्व समीपे श्रूयमाणस्य यथा प्रत्येकं संबंधः तथा अत्रापि अन्त्य शब्दस्य उभयत्र अन्वयः। यथा हलन्त्यम हलन्त्यम इति। अर्थात हल सूत्रस्य अन्त्यम हल रूपान्त्यम च इति एवं समन्वयः करणीयः। तत्र हल हल इति द्वयम् अस्ति। यत् अन्त्यपदम् अस्ति तत्र द्वन्द्वादौ द्वन्द्वमध्ये द्वन्द्वन्ते च श्रूयमाणं पदं प्रत्येकम् अभिसंबध्यते। अनेन न्यायेन अन्त्यशब्दस्य उभयत्र हलपदेन अन्वयः भवति। एवं च हलन्त्यं हलन्त्यम् इति सूत्रद्वयं जातं। प्रथम हलन्त्यं सूत्रस्य अर्थः भवति हल सूत्रान्त्यं, द्वितीय हलन्त्यं सूत्रस्य अर्थः भवति हल रूपान्त्यम् इति। हल सूत्रस्य अन्त्यम् इति अर्थे विवक्षिते भेदे षष्ठी प्रयुज्यते। परन्तु यत् द्वितीयं सूत्रम् अस्ति हल रूपान्त्यम् इत्यत्र यह हल तदेव अन्त्यम् इति उभयोः भेदाभावात् षष्ठी कथं स्यात् इति प्रश्नः समुदेति। अस्य निराकरणं नागेशेन क्रियते। अन्त्ये राहुः शिरः इतिवत् षष्ठी। यथा राहुः शिरः इत्यत्र षष्ठी भवति तथैव अत्रापि अभेदे षष्ठी। अर्थात यह राहुः स एव शिरः, राहुरेव शिरः ततो भिन्नं केतुपदवाच्यम्। तथा च राहुः शिररूपत्वे द्वयोः भेदो नास्ति, किन्तु भेदम् आरोप्य राहुः शिरः इत्यत्र षष्ठी विधीयते। हलन्त्यम् इत्यत्रापि भेदरूपम् आरोप्य षष्ठी कल्पनया, अतः न दोषः। उच्चारयिता यः वक्ता पाणिनिः एकशेषेण निर्दिशति, बोधाः श्रोता तु तम अर्थम आवर्त्य जानाति। श्रोतॄणां बोधाय आवृत्तिरेव करणीया। भाष्यकारेण यदुक्तं तत्र कयट व्याख्यानं कीदृशम् अस्ति इत्यस्मिन् विषये विचारः करिष्यते। हल समीपो लकारयित् हल रूपान्त्यं च इति कयटेन व्याख्या कृता। अर्थात कयटमते केवलं हल पदस्य आवृत्तिः करणीया। तथा च हस्य ल हल इति षष्ठी समासं विधाय लकार समीपे यो लकारः इति एको अर्थः प्रदर्शितः। अपरस्य अर्थः हल रूपान्त्यम् इति। एवं च अनन्याश्रय दोषो नास्ति इति भाष्यं व्याख्यातं कयटेन। वस्तुतः कयट व्याख्यानं न युक्तं, तथा सति हल इत्संज्ञो भवति, हलन्त्यं च इद भवति इति भाष्यकारः निर्दिश्येत। परन्तु एतादृशे अर्थे निर्देशः नैव कृतः। इत्थं हलन्त्यं सूत्रस्य व्याख्यानं समाप्तम्। अधुना पाठ्यांश संग्रह उपस्थाप्यते। हलन्त्यम् इति संज्ञा सूत्रम्। अनेन सूत्रेण इत्संज्ञा विधीयते। हलन्त्यं भवति उद्देश्यम् इति पदं विधेयम्। हलन्त्यम् इत्यत्र षष्ठी तत्पुरुष समासः अथवा
सुप्सुपा समास अंगीकरणीय। हल पदार्थस्य ज्ञानम इत पदार्थ ज्ञानाधीनम, इत पदार्थस्य ज्ञानम हल पदार्थ ज्ञानाधीनम, तथा च परस्परम ज्ञानम परस्पर ज्ञानाधीनम। अतः अनन्याश्रय दोष भवति। अनन्याश्रयाणि कार्याणि न प्रकल्पन्ते इति भाष्ये उक्तम्। अनन्याश्रय दोष परिहाराय हलन्त्यम इति सूत्रस्य आवृत्तिः कृता दीक्षितेन। अनन्याश्रय दोष परिहाराय हयवरट इति सूत्रात् आरभ्य सससर इति अंतम उद्दिश्य हल संज्ञा विधेया इति नागेशेन समाहितम्। किंतु दशसूत्रावृत्तौ महद्गौरवं स्यात् इति अयम् उपायो न युक्तः। सूत्रद्वयस्य स्थाने सूत्रत्रयं विधाय अनन्याश्रय दोष वारितः नागेशेन। अत्र पक्षे ज्ञान उत्पादकस्य मनोव्यापारस्य यत् गौरवं तन्नादरणीयम् इति उक्त्वा तदपि प्रत्याख्यातम्। आसमन्तात् एति बुद्धि विषयं गच्छति इति व्युत्पत्त्या सहेता शब्दस्य अर्थः मध्यगवर्णः इति स्वीकृत्य अनन्याश्रयः परिहृतः नागेशेन। परन्तु अयमपि पक्षः नागेशेन प्रत्याख्यातः। महाभाष्यकारस्य मते हलन्त्यं सूत्रे एकशेष निर्देशात् अनन्याश्रयो न भवति। हल च हल इति अर्थात हल सूत्रान्त्यं हल रूपान्त्यं च इति अर्थद्वयं लभ्यते इति सम।